अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 11 श्लोकास् 18 to 41। मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगम् दिव्यैर्द्वादशभिर्वर्षैः सावधानं निरूपितम् चत्वारि त्रीणि द्वे चैकम् कृतादिषु यथाक्रमम् सङ्ख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यः कालः शतसङ्ख्ययोः तमेवाहुर्युगं तज्ज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान्मनुजान् कृते समनुवर्तते स एवान्येषु अधर्मेण व्यतिपादेन वर्धता त्रिलोक्यायुगसाहस्रम् बहिराब्रह्मणो दिनम् तावत्येव निशातात यन्निमीलति विश्वसृक् निशावसान आरब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनून् भुञ्जंश्चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिम् मन्वन्तरेषु मनवः तद्वंश्या ऋषयः सुराः भवन्ति चैव युगपत् सुरेशाश्चानुये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यनृ पितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वम् अवत्युदितपौरुषः तमो मात्रामुपादाय प्रतिसंरुद्धविक्रमः कालेनानुगताशेष आस्ते तूष्णीं दिनात्यये तमेवान्वपि धीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायां निर्मुक्तशशिभास्करम् त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निना यान्त्यूष्मणा महर्लोकात् जनं भृग्वादयोर्दिताः तावत् त्रिभुवनं सद्यः कल्पान्तैधिकसिन्धवः प्लावयन्त्युत्कटाटोप चण्डवातेरितोर्मयः अन्तः स तस्मिन् सलिले आस्ते अनन्तासनो हरिः योगनिद्रानिमीलाक्षः स्तूयमानो जनालयैः एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयः यदर्थमायुषस्तस्य परार्थमभिधीयते पूर्वः परार्धोपक्रान्तो ह्यपरोऽध्य प्रवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत् कल्पो यत्राभवद्ब्रह्मा
शब्दब्रह्मेति यं विदुः तस्यैव चान्ते कल्पोऽभूत् यं पात्ममभिचक्षते यद्धरेर्नाभिसरस आसील्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्यापि भारत वाराह इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्धाख्यो निमेष उपचर्यते अव्याकृतस्य अनन्तस्य अव्याकृतस्यानन्तस्य अनादेर्जगदात्मनः कालोऽयं परमाण्वादिः द्विपरार्धान्त ईश्वरः नैवेशितुं प्रभुर्भूम्ना ईश्वरो धाममानिनाम् विकारैः सहितो युक्तैः विशेषादिभिरावृतः आण्डकोशो बहिरयं पञ्चाशत्कोटिविस्तृतः दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो हि अण्डराशयः कोटिशो ह्यण्डराशयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकादशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।